मिथिलापुरनायिकां राघवाणमलङ्कारं वैदेहानामलङ्क्रियां रघूणां कुलदीपं च निमीनां कुलदीपिकां सूर्यवंशसमुद्भूतं सोमवंशसमुद्भवाम् पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः वसिष्ठानुमताचारं शतानन्दमतानुगां कौसल्यागर्भसम्भूतं वेदिगर्भोदितां स्वयं पुण्डरीकविशालाक्षं स्फुरदिन्दीवरेक्षणां चन्द्रकान्ताननां भोजं चन्द्रबिम्बोपमाननां मत्तमातङ्गगमनं मत्तहंसवधूगतां चन्दनार्धभुजामध्यं कुङ्कुमार्धकुचस्थलीं चापालङ्कृतहस्ताब्जं पद्मालङ्कृतपाणिकां शरणागतगोप्तारं प्रणिपादप्रसादिकां कालमेघनिभं रामं कार्तस्वरसमप्रभां दिव्यसिंहासनासीनं दिव्यस्रग्वस्त्रभूषणाम् अनुक्षणां कटाक्षाभ्याम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्यसदृशाकारौ त्रैलोक्यगृहदम्पती इमौ युवां प्रणम्याहं भजाम्यधकृतार्थताम् अनेकस्तौति यस्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्या सम्पदः सकलार्धदाः एवं श्रीरामचन्द्रस्य जानक्याश्च विशेषतः कृतं हनुमता पुण्यं स्तोत्रं सद्यो विमुक्तिदम् यः पठेत् प्रातरुद्धाय सर्वान् कामनवाप्नुयात् सर्वान् कामनवाप्नुयात् अयोध्यापुरनेतारं मिथिलापुरनायिकां राघवाणमलङ्कारं वैदेहानामलङ्क्रियां रघूणां कुलदीपं च निमीनां कुलदीपिकां सूर्यवंशसमुद्भूतं सोमवंशसमुद्भवाम् पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः वसिष्ठानुमताचारं शतानन्दमतानुगां कौसल्यागर्भसम्भूतं वेदिगर्भोदितां स्वयं पुण्डरीकविशालाक्षं स्फुरदिन्दीवरेक्षणां चन्द्रकान्ताननां भोजं चन्द्रबिम्बोपमाननां मत्तमातङ्गगमनं मत्तहंसवधूगतां चन्दनार्धभुजामध्यं कुङ्कुमार्धकुचस्थलीं चापालङ्कृतहस्ताब्जं पद्मालङ्कृतपाणिकां शरणागतगोप्तारं प्रणिपादप्रसादिकां कालमेघनिभं रामं कार्तस्वरसमप्रभां दिव्यसिंहासनासीनं दिव्यस्रग्वस्त्रभूषणाम्
अनुक्षणां कटाक्षाभ्याम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्यसदृशाकारौ त्रैलोक्यगृहदम्पती इमौ युवां प्रणम्याहं भजाम्यधकृतार्थताम् अनेकस्तौति यस्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्या सम्पदः सकलार्थदाः एवं श्रीरामचन्द्रस्य जानक्याश्च विशेषतः कृतं हनुमता पुण्यं स्तोत्रं सद्यो विमुक्तिदम् यः पठेत् प्रातरुद्धाय सर्वान् कामनवाप्नुयात् सर्वान् कामनवाप्नुयात् अयोध्यापुरनेतारं मिथिलापुरनायिकां राघवानमलङ्कारं वैदेहानामलङ्क्रियां रघूणां कुलदीपञ्च निमीनां कुलदीपिकां सूर्यवंशसमुद्भूतं सोमवंशसमुद्भवाम् पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः वसिष्ठानुमताचारं शतानन्दमतानुगाम् कौसल्यागर्भसम्भूतं वेदिगर्भोदितां स्वयं पुण्डरीकविशालाक्षं स्फुरदिन्दीवरेक्षणां चन्द्रकान्ताननां भोजं चन्द्रबिम्बोपमानानां मत्तमातङ्गगमनं मत्तहंसवधूगतां चन्दनार्धभुजामध्यं कुङ्कुमार्धकुचस्थलीं चापालङ्कृतहस्ताभ्यं पद्मालङ्कृतपाणिकां शरणागतगोप्तारं प्रणिपादप्रसादिकां कालमेघनिभं रामं कार्तस्वरसमप्रभां दिव्यसिंहासनासीनं दिव्यस्रग्वस्त्रभूषणाम् अनुक्षणां कटाक्षाभ्याम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्यसदृशाकारौ त्रैलोक्यगृहदम्पती इमौ युवां प्रणम्याहं भजाम्यधकृतार्थताम् अनेकस्तौति यस्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्या सम्पदः सकलार्थदाः एवं श्रीरामचन्द्रस्य जानक्याश्च विशेषतः कृतं हनुमता पुण्यं स्तोत्रं सद्यो विमुक्तिदम् यः पठेत् प्रातरुद्धाय सर्वान् कामनवाप्नुयात् सर्वान् कामनवाप्नुयात् अयोध्यापुरनेतारं मिथिलापुरनायिकां राघवानमलङ्कारं वैदेहानामलङ्क्रियां रघूणां कुलदीपञ्च निमीनां कुलदीपिकां सूर्यवंशसमुद्भूतं सोमवंशसमुद्भवाम् पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः
वसिष्ठानुमताचारं शतानन्दमतानुगाम् कौसल्यागर्भसम्भूतं वेदिगर्भोदितां स्वयं पुण्डरीकविशालाक्षं स्फुरदिन्दीवरेक्षणाम् चन्द्रकान्ताननाम्भोजं चन्द्रबिम्बोपमाननां मत्तमातङ्गगमनं मत्तहंसवधूगताम् चन्दनार्धभुजामध्यं कुङ्कुमार्धकुचस्थली चापालङ्कृतहस्ताब्जं पद्मालङ्कृतपाणिकाम् शरणागतगोप्तारं प्रणिपादप्रसादिकां कालमेघनिभं रामं कार्तस्वरसमप्रभां दिव्यसिंहासनासीनं दिव्यस्रग्वस्त्रभूषणाम् अनुक्षणां कटाक्षाभ्याम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्यसदृशाकारौ त्रैलोक्यगृहदम्पती इमौ युवां प्रणम्याहं भजाम्यधकृतार्थताम् अनेकस्तौति यस्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्या सम्पदः सकलार्धदाः एवं श्रीरामचन्द्रस्य जानक्याश्च विशेषतः कृतं हनुमता पुण्यं स्तोत्रं सद्यो विमुक्तिदम् यः पठेत् प्रातरुद्धाय सर्वान् कामनवाप्नुयात् सर्वान् कामनवाप्नुयात् अयोध्यापुरनेतारं मिथिलापुरनायिकां राघवाणमलङ्कारं वैदेहानामलङ्क्रियाम् रघूणां कुलदीपं च निमीनां कुलदीपिकां सूर्यवंशसमुद्भूतं सोमवंशसमुद्भवाम् पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः वसिष्ठानुमताचारं शतानन्दमतानुगाम् कौसल्यागर्भसम्भूतं वेदिगर्भोदितां स्वयं पुण्डरीकविशालाक्षं स्फुरदिन्दीवरेक्षणाम् चन्द्रकान्ताननाम्भोजं चन्द्रबिम्बोपमाननां मत्तमातङ्गगमनं मत्तहंसवधूगताम् चन्दनार्धभुजामध्यं कुङ्कुमार्धकुचस्थली चापालङ्कृतहस्ताब्जं पद्मालङ्कृतपाणिकाम् शरणागतगोप्तारं प्रणिपादप्रसादिकां कालमेघनिभं रामं कार्तस्वरसमप्रभां दिव्यसिंहासनासीनं दिव्यस्रग्वस्त्रभूषणाम् अनुक्षणां कटाक्षाभ्याम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्यसदृशाकारौ त्रैलोक्यगृहदम्पती इमौ युवां प्रणम्याहं भजाम्यधकृतार्थताम् अनेकस्तौति यस्तुत्यं रामं सीतां च भक्तितः
तस्य तौ तनुतां पुण्या सम्पदः सकलार्धदाः एवं श्रीरामचन्द्रस्य जानक्याश्च विशेषतः कृतं हनुमता पुण्यं स्तोत्रं सद्यो विमुक्तिदम् यः पठेत् प्रातरुद्धाय सर्वान् कामनवाप्नुयात् सर्वान् कामनवाप्नुयात् अयोध्यापुरनेतारं मिथिलापुरनायिकां राघवाणमलङ्कारं वैदेहानामलङ्क्रियां रघूणां कुलदीपञ्च निमीनां कुलदीपिकां सूर्यवंशसमुद्भूतं सोमवंशसमुद्भवाम् पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः वसिष्ठानुमताचारं शतानन्दमतानुगाम् कौसल्यागर्भसम्भूतं वेदिगर्भोदितां स्वयं पुण्डरीकविशालाक्षं स्फुरदिन्दीवरेक्षणां चन्द्रकान्ताननां भोजं चन्द्रबिम्बोपमाननां मत्तमातङ्गगमनं मत्तहंसवधूगतां चन्दनार्धभुजामध्यं कुङ्कुमार्धकुचस्थलीं चापालङ्कृतहस्ताब्जं पद्मालङ्कृतपाणिकां शरणागतगोप्तारं प्रणिपादप्रसादिकां कालमेघनिभं रामं कार्तस्वरसमप्रभां दिव्यसिंहासनासीनं दिव्यस्रग्वस्त्रभूषणाम् अनुक्षणां कटाक्षाभ्याम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्यसदृशाकारौ त्रैलोक्यगृहदम्पती इमौ युवां प्रणम्याहं भजाम्यधकृतार्थताम् अनेकस्तौति यस्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्या सम्पदः सकलार्धदाः एवं श्रीरामचन्द्रस्य जानक्याश्च विशेषतः कृतं हनुमता पुण्यं स्तोत्रं सद्यो विमुक्तिदम् यः पठेत् प्रातरुद्धाय सर्वान् कामनवाप्नुयात् सर्वान् कामनवाप्नुयात् अयोध्यापुरनेतारं मिथिलापुरनायिकां राघवाणमलङ्कारं वैदेहानामलङ्क्रियां रघूणां कुलदीपञ्च निमीनां कुलदीपिकां सूर्यवंशसमुद्भूतं सोमवंशसमुद्भवाम् पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः वसिष्ठानुमताचारं शतानन्दमतानुगाम् कौसल्यागर्भसम्भूतं वेदिगर्भोदितां स्वयं पुण्डरीकविशालाक्षं स्फुरदिन्दीवरेक्षणां चन्द्रकान्ताननां भोजं चन्द्रबिम्बोपमाननां मत्तमातङ्गगमनं मत्तहंसवधूगतां
गताम् चन्दनार्धभुजामध्यं कुङ्कुमार्धकुचस्थली चापालङ्कृतहस्ताभ्यं पद्मालङ्कृतपाणिकाम् शरणागतगोप्तारं प्रणिपादप्रसादिकां कालमेघनिभं रामं कार्तस्वरसमप्रभां दिव्यसिंहासनासीनं दिव्यस्रग्वस्त्रभूषणाम् अनुक्षणां कटाक्षाभ्याम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्यसदृशाकारौ त्रैलोक्यगृहदम्पती इमौ युवां प्रणम्याहं भजाम्यधकृतार्थताम् अनेकस्तौति यस्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्या सम्पदः सकलार्धदाः एवं श्रीरामचन्द्रस्य जानक्याश्च विशेषतः कृतं हनुमता पुण्यं स्तोत्रं सद्यो विमुक्तिदम् यः पठेत् प्रातरुद्धाय सर्वान् कामनवाप्नुयात् सर्वान् कामनवाप्नुयात् इति हनुमत्कृत सीतारामस्तोत्रं सम्पूर्णम्।